हरिः ओं नमः सर्वेभ्यः। अद्य व्याकरणशास्त्रप्रवेशकक्षायाः 37तमं दिनम्। अस्यां गुरुपूर्णिमायां गुरुवासिषे वयं प्रार्थयामहे। एकवारं गतकक्षायाः पाठम् एकवारं पश्यामः, ततः परं वयम् अद्यतनकक्षां प्रति गच्छामः। तत्र त्रीणि सूत्राणि वयं दृष्टवन्तः। अचोरहाभ्यां द्वे, शरचि शरोचि अनन्तरम् अ आ इत्येवं। तत्र अचोरहाभ्यां द्वे तथा अनचि च शरोचि एतानि त्रीणि सूत्राणि द्वित्वविधायकानि सूत्राणि तद्वयं ज्ञातवन्तः। तत्र अनचि च इत्येतत् सूत्रम् इको-एनचि सन्दर्भे वयं पठितवन्तः। तत्र सुध्यपासेः तत्र धकारस्य द्वित्वार्थं तत् सूत्रम् आवश्यकमिति मत्वा तत्रैव अस्माभिः अध्ययनं कृतम्। अत्र पुनः तस्मिन्नेव द्वित्वप्रकरणे अन्यानि अथवा अन्ये द्वे सूत्रे तत्र स्तः। ते सूत्रे अपि अस्माभिः पठिते गतकक्षायाम्। अस्तु, अत्र अचोरहाभ्यां द्वे इत्यत्र किम् उच्यते? यत्र यत्र यर्वर्णः तस्मात् पूर्वं रहवर्णौ पुनः तस्मात् पूर्वं यत्र अच्वर्णः भवति तत्र यर्वर्णस्य द्वित्वं भवति इत्येतत् दृष्टं। तत्र उदाहरणं तु गौर्यौ इत्यत्र यकारः यर्वर्णः अस्ति, ततः पूर्वं रेफवर्णः अस्ति, ततः पूर्वम् औकारः अस्ति। अतः अनेन अचोरहाभ्यां द्वे इत्यनेन सूत्रेण तत्र यकारस्य द्वित्वं भवति इत्येतद् वयं दृष्टवन्तः। तथा अर्कः अनन्तरं ब्रह्मा इत्येतद् वयं तत्र उदाहरणरूपेण दृष्टवन्तः। पुनः अनचि च एतद् स्थूलरूपेण वयं दृष्टवन्तः। तत्र उदाहरणं तु कृष्णः इति एकम् उदाहरणं। तत्र यत्र यत्र यर्वर्णः भवति तस्मात् पूर्वम् अच्वर्णः तथा तस्मात् परम् अनच्वर्णः यत्र भवति तत्र सर्वत्र द्वित्वं भवति इत्येवं वयं ज्ञातवन्तः। उदाहरणं कृष्णः इति। पुनः तृतीयं सूत्रं शरोचि। तत्र यदा यर्वर्णस्य द्वित्वं भवति, यदि सः यर्वर्णः षर्वर्णः भवति, नाम शकारः वा षकारः वा सकारः वा भवति चेत् तदानीम् अचि परे तस्य द्वित्वं न भवति इति अत्र उच्यते। अत्र उदाहरणं चतुर्षु इत्यत्र षकारस्य द्वित्वं न भवति, तथा वर्षति इत्यत्र अपि षकारस्य द्वित्वं न भवति। आदर्शः तथा स्पर्शः इत्यत्र अपि षकारस्य द्वित्वं न भवति। किमर्थं? तस्मात् परं तत्र अच्वर्णः अस्ति इति कारणेन तत्र द्वित्वं न भवति इति दृष्टवन्तः। अस्तु, इदानीम् अन्तिमं सूत्रं वयं दृष्टवन्तः। अन्तिमं सूत्रं नाम गतकक्षायाः अन्तिमं सूत्रं तथा अच् प्रकरणस्य अपि अन्तिमं सूत्रम्, अष्टाध्याय्याः अपि अन्तिमं सूत्रम् एतत् अ आ इति। तत्र प्रथमः अकारः विवृतः अकारः, द्वितीयः अकारः संवृतः अकारः। अत्र अनेन ज्ञायते यत्र यत्र शास्त्रे अकारः ह्रस्वकारः प्रयुज्यते तत्र सर्वत्र तस्य अकारस्य विवृतत्वमेव स्वीकरणीयम् इति ज्ञायते। अतः शास्त्रे सर्वत्र ह्रस्वकारः विवृतः। यदि अनेन सूत्रेण तादृशविवृताकारस्य संवृताकारादेशः भवति इति ज्ञेयम्। तेन तत्र अच् सन्धिप्रकरणं तत्र समापितं। इमानि सर्वाणि सूत्राणि अस्माभिः अधीतानि। इदानीम् अग्रे अत्र अस्मिन् लघुसिद्धान्तकौमुदीवर्गे 4 प्रकरणानि अस्माभिः स्वीकृतानि। संज्ञाप्रकरणं तथा अच् सन्धिप्रकरणं, हल् सन्धिप्रकरणं, विसर्गसन्धिप्रकरणम् इत्येव। तत्र अच् सन्धिप्रकरणम् इदानीं समाप्तम्। आहत्य इतोपि प्रकरणद्वयम् अवशिष्टं वर्तते, हल् सन्धिप्रकरणं तथा विसर्गसन्धिप्रकरणम्। अद्य वयं हल् सन्धिप्रकरणम् आरभामहे। तत्र हल् सन्धि प्रकरणं कथं वयं वदामः? अत्र हल् सन्धिः इति पृच्छामः चेत् यत्र हल् वर्णाश्रितं कार्यं भवति तादृशः
सन्धिः हल् सन्धिः इति वक्तुं शक्नुमः। यत्र अच्वर्णाश्रितं कार्यं भवति तत्र अच् सन्धिः। उदाहरणम् एकोयनचि इत्यत्र एकवर्णस्य यणादेशः भवति। यद्यपि यणादेशः हल् वर्णः भवति तथापि सः आदेशः अच्वर्णाश्रितमेव भवति। अतः इकः आश्रयनेन तत्र यणादेशः भवति इति कारणेन सः सन्धिः अच् सन्धिः भवति। तद्वत् एव यत्र यत्र हल् वर्णम् आश्रित्य कानिचन सन्धिकार्याणि भवन्ति तत्र हल् सन्धिः इति उच्यते। इदानीं सन्धिकार्याणि नाम कानि कार्याणि भवितुम् अर्हन्ति? तत्र पूर्वम् अस्माभिः दृष्टम् अच् सन्धिप्रकरणे तत्र प्रायशः त्रीणि कार्याणि भवन्ति। आदेशकार्यम्, आगमकार्यं, लोपकार्यम् इति। तथा प्रकृतिभावमपि वयं दृष्टवन्तः, परन्तु प्रकृतिभावः पृथक् कार्यं न भवति। उपरि उक्तानां कार्याणां निषेधः एव प्रकृतिभावः। अतः यत्र लोपकार्यं न भवति, यत्र यत्र आगमकार्यं न भवति, आदेशकार्यं न भवति, तत्र प्रकृतिभावः इति नाम। अतः निषेधार्थः एव प्रकृतिभावः। तत्र पृथक् कार्यं नास्ति, परन्तु केचन पृथक् कार्यरूपेण स्वीकुर्वन्ति, तद्भिन्नं। परन्तु आहत्य तत्र त्रीणि कार्याणि एव प्रमुखतया भवन्ति: आदेशकार्यम्, आगमकार्यं, लोपकार्यं। तथा एतानि कार्याणि यत्र हल् वर्णाश्रितानि भवन्ति तानि कार्याणि हल् सन्धिकार्याणि, तत्र हल् सन्धिः वर्तते इति ज्ञातुं शक्नुमः। अतः क्रमशः एकवारम् उदाहरणं वयं पश्यामः। अत्र आदेशस्य उदाहरणं, हल् सन्धौ आदेशस्य उदाहरणं, तथा आगमस्य तथा लोपस्य अपि वयं पश्यामः। अत्र आदेशस्य तत्र उक्तिः वर्तते यथा शत्रुवदादेशः इति। इत्युक्ते स्थानिनः स्थाने आदेशः भवति अथवा स्थानि नैव तिष्ठति इति तत्र अर्थः। अतः स्थानि निर्गच्छति, स्थानिनः स्थाने आदेशः भवति इति। अत्र शत्रुवदादेशः, अत्र उदाहरणं वागीशः इत्यत्र वाक् ईशः इत्यत्र ककारः वस्तुतः तत्र भवति। वर्गीयप्रथमः वर्णः ककारः तत्र भवति। ककारस्य स्थाने जष्ट्वात् तत्र वर्गतृतीयः तत्र आदेशः भवति। अतः वागीशः एवं रूपं भवति। अतः अत्र ककारस्य स्थाने गकारः अभूत् इति कारणेन तत्र आदेशः इति उच्यते, गकारः। तथा आगमकार्यस्य उदाहरणं, तत्र पुनः मित्रवत् आगमः इति उच्यते। यथा मित्रं पार्श्वे आगत्य तिष्ठति तथा आगमः अपि स्थानिनः पार्श्वे तिष्ठति इति तत्र अर्थः। तत्र एकम् उदाहरणं तस्मिन् इति इत्यत्र नकारद्वयम् अस्ति। तत्र एकः नकारः तस्मिन् इत्यस्य नकारः, अपरनकारः यः अस्ति सः नकारः आगमनकारः। अतः तत्र पूर्वतनकारस्य छेदम् अकृत्वा सः नकारः पार्श्वे तिष्ठति इति कारणेन सः नकारः आगमः। अतः मित्रवदागमः। पुनः लोपकार्यस्य उदाहरणमेकं पश्यामः। अत्र अदर्शनं लोपः इत्यनेन लोपः संज्ञाविधायकं विधानं ज्ञायते। तत्र उदाहरणम् एत इमे इत्यत्र एते इमे इति स्थितिः। तत्र एकारस्य अयादेशः भवति। अतः एतै इमे इति भवति। पुनः एतै इमे इति यकारसहितं रूपं तत्र भवति। पुनः यकारस्य अकारस्य च लोपशाकल्यस्य इत्यनेन विकल्पेन लोपः भवति। अतः एत इमे इति यकारस्य लोपे कृते एत इमे इति रूपम्। अतः यकारस्य लोपः, अतः हल् वर्णस्य लोपः भवति इति कारणेन एतदपि अत्र उदाहरणं भवितुम् अर्हति। अतः अत्र सर्वत्रापि हल् वर्णस्य एव कार्यं, हलाश्रितं कार्यमेव तत्र भवति। अत्र आदेशः, तथा आगमः, तथा लोपः, इमानि त्रीणि कार्याणि अपि हलाश्रितानि एव अत्र भवन्ति। अतः एतानि अत्र हल् सन्धिकार्याणि इत्यपि भवन्ति। इदानीम् अत्र प्रकृतिभावः न भवति, स्वरेष्वेव प्रकृतिभावः भवति, परन्तु अत्र प्रकृतिभावः अस्माकं पाठ्यक्रमे नास्ति। अतः तस्मिन् विषये चिन्तां मा कुर्मः। इदानीं
अग्रे गच्छामः। इदानीं हल् सन्धि यथा अच् सन्धिप्रकरणे प्रायशः 50 अधिकसूत्राणि वयं दृष्टवन्तः, तथा अत्र हल् सन्धि प्रकरणे अपि 40 अधिकसूत्राणि वयं पश्यामः, प्रायशः 40 and above. सो 40 सूत्राणि तत्र हल् सन्धि प्रकरणे सन्ति। सो तानि सूत्राणि मया एतादृशं तत्र गणेषु स्थापितानि अथवा अन्तर्भावितानि सन्ति। अत्र पश्यामः चेत् आहत्य 2 एव संज्ञासूत्रे तत्र स्तः, विरामावसानं तस्य परमाम्रेडितम् आम्रेडितम् इति तत्र अवसानसंज्ञा तथा आम्रेडितसंज्ञा च तत्र उच्यते। अत्र कथं भवति इति चेत् यदि वयं लघुसिद्धान्तकौमुदीं वयं पठन्तः गच्छामः तदानीम् आरम्भे एव संज्ञासूत्राणि परिभाषासूत्राणि एतानि आधिक्येन दृश्यन्ते। यथा संज्ञा प्रकरणं पश्यामः तत्र प्रायशः सर्वाणि सूत्राणि अपि संज्ञासूत्राणि एव। पुनः अच् सन्धौ पुनः तेषाम् आधिक्यं न्यूनं भवति। पुनः अत्र हल् सन्धि प्रकरणे इतोपि न्यूनं भवति, यतः अस्माभिः आवश्यक्यः संज्ञाः तत्र अस्माभिः पूर्वमेव पठिताः इति कारणेन अत्र नूतनसंज्ञानामेव अध्ययनम् अत्र भवति इति कारणे अत्र प्रायशः अस्मिन् प्रकरणे संज्ञाद्वयमेव अपेक्षितम् इति कारणे तत्र सूत्रद्वयमेव भवति। तद्वत् एव परिभाषासूत्राणि अपि 3 एव दृश्यन्ते लघुसिद्धान्तकौमुद्यां। तस्मादित्युत्तरस्य आदेः परस्य आद्यन्तौ टकिटौ। अत्रापि एतेषु 3 अपि 2 सूत्रे अस्माभिः पूर्वमेव पठिते। तस्मादित्युत्तरस्य तथा आदेः परस्य। आदेः परस्य इत्येतत्तु आदेशविधाने वयं दृष्टवन्तः। तत्र 4 सूत्राणि दृष्टवन्तः, ङिच्छ एवं तत्र आदेः परस्य एतदपि एकं सूत्रम्। अत्र नूतनं सूत्रं पश्यामः चेत् आद्यन्तौ टकितौ, एतदेव नूतनं सूत्रम्। अन्यानि सर्वाणि सूत्राणि अपि विधिसूत्राणि एव। तत्र विधिसूत्रेषु पुनः मया एतादृशाः गणाः कृताः। तत्र साधारण हल् सन्धि विधिसूत्राणि यथा जलाञ्जशोन्ते स्तोः ष्टुनाष्टुः ष्टुनाष्टुः एवं झोजरि सवर्णे एतावत्पर्यन्तं सूत्राणि। पुनः अनुस्वारसम्बद्धसूत्राणि मौनुस्वारः इत्यस्मादारभ्य पुनः ङमो रस्वादचि ङमुन्नित्यम् एतावत्पर्यन्तं तत्र द्वितीयः गणः। तृतीयः गणः तत्र ऋत्वविधायकं सूत्रं। तत्र शास्त्रे क्वचित् ऋकारः अथवा ऋकारः न ऋ इति आदेशः विधीयते। तत्र कथं विधीयते इति एतत् वयम् अत्र पठिष्यामः ऋत्वप्रकरणे। पुनः तुगागमे तत्र सूत्रद्वयं। क्वचित् तत्र तुक् इति आगमः कश्चन भवति, तत् कुत्र भवति कथं भवति अत्र ज्ञायते। पुनः अत्र विसर्गसम्बद्ध 3 सूत्राणि अत्र भवन्ति। कुपोः कफौ च खरवसानियो विसर्जनीयस्य सः। एतानि 3 सूत्राणि विसर्गसन्धिसूत्राणि। यथा अस्माभिः कानिचन हल् सन्धिसूत्राणि अच् सन्धिप्रकरणे दृष्टानि, तथा विसर्गसन्धिसूत्राणि कानिचन अत्र हल् सन्धिप्रकरणे अस्माभिः द्रक्ष्यन्ते। अतः अत्र किमर्थं तत्र विसर्गसन्धिसूत्राणि अत्र सन्ति इति न पृष्टव्यं। किमर्थमित्येत् तत्र सः सन्दर्भः अत्र हल् सन्धिप्रकरणे वर्तते इति कारणेन तत्र विसर्गसन्धिसूत्राणि कानिचन अत्र सन्ति। अतः आहत्य 3 एव सूत्राणि इति न मन्तव्यम्। अत्र विसर्गसन्धिप्रकरणे पुनः तत्र प्रायशः इतोपि आहत्य 10 सूत्राणि भवन्ति विसर्गसन्धेः। अत्र 3, पुनः अग्रिमप्रकरणे वयं 7 सूत्राणि वयं पठिष्यामः। सो तथा क्रमः वर्तते। अस्तु, इदानीम् अत्र इतोपि अपरः मुख्यः विषयः अपि तत्र वर्तते। अत्र एकवारं सर्वत्र सूत्रसङ्ख्याम् एकवारं पश्यन्तु। सर्वत्र पश्यामः चेत् अत्र विधिसूत्राणां सर्वत्र विधिसूत्राणां संख्यां पश्यामश्चेत् तत्र त्रिपाद्याः संख्या तत्र विद्यते। अत्र अष्टमाध्यायस्य द्वितीयपादात् त्रिपादी आरभ्यते इति वयं जानीमः।
अतः इमानि सर्वाणि हल् सन्धिसूत्राणि सर्वाण्यपि त्रिपाद्यामेव भवन्ति। अतः यदि त्रिपाद्याम् इमानि सूत्राणि भवन्ति, इदानीं यदि अच् सन्धिप्रकरणं स्वीकुर्मः चेत् तथा नास्ति। अच् सन्धिसूत्राणि षष्ठमाध्यायस्य प्रथमपादे आसन्, परन्तु एतानि सर्वाणि सूत्राणि तथा अल् सन्धि तथा विसर्गसन्धि एतानि सूत्राणि आधिक्येन न प्रायशः 99% यावत् त्रिपाद्यामेव भवन्ति। अत्र त्रिपाद्यां भवन्ति इत्यत्र कः विशेषः इति चेत् तत्र पूर्वत्रासिद्धम् इत्येतद् अधिकारः तत्र प्रवर्तते। अत्र पूर्वत्रासिद्धम् इत्यनेन एतानि सूत्राणि सप्ताध्यायीं प्रति असिद्धानि सन्ति। अतः परन्तु एतत् सर्वम् अच् सन्धिप्रकरणे नासीत्। किमर्थं? तत्र अच् सन्धिप्रकरणं सपादसप्ताध्याय्याम् आसीत्, अतः तत्र सूत्रक्रमः अनावश्यकः। अत्र कथमपि सूत्राणि प्रयोक्तुं शक्नुमः यदि सूत्रस्य निमित्तानि सम्यक् भवन्ति। इकोयनिचि इत्यत्र यत्र इक्वर्णः ततः परम् अच्वर्णः भवति, यदि सन्दर्भः संहिता तत्तरो भवति तत्र यणादेशः अवश्यं भवति। अतः तत्र सूत्रसङ्ख्या अनावश्यकी। परन्तु अत्र हल् सन्धिप्रकरणं तथा विसर्गसन्धिप्रकरणं वयं पश्यामः चेत् तत्र सूत्राणि सर्वाणि अपि त्रिपाद्यां वर्तन्ते। तत्र पूर्वत्रासिद्धम् इत्यनेन सूत्रेण व्यापृतानि इमानि सूत्राणि इति कारणेन अत्र सूत्रसङ्ख्या अवश्यं स्मर्तव्या। अत्र सूत्रसङ्ख्या स्मर्तव्या इत्यस्य अपेक्षया कस्मात् सूत्रात् परं किं सूत्रं भवति तद् अस्माभिः स्मर्तव्यम्। अतः इदानीं पुनः कस्मात् सूत्रात् परं किं सूत्रम् इत्यस्य अपेक्षया अहं किं वदामि, कस्य कार्यात् परं किं कार्यं तत्र भवति एतस्य स्मरणं सरलं भवति। इदानीं सूत्रसङ्ख्याम् अथवा सूत्राणि क्रमशः स्मरणीयानि चेत् तत्र क्लेशः भवति। यदा वयम् अष्टाध्याय्याः कण्ठस्थीं कुर्मः तदानीं शक्यते, परन्तु यदि तादृशं कर्तुं न शक्नुमः, न्यूनातिन्यूनं वयं कस्मात् कार्यात् परं किं कार्यं तत्र प्रवर्तते तत् ज्ञानम् अवश्यम् अस्माभिः ज्ञातव्यम्। अतः इदानीम् अत्र पश्यामः चेत् अत्र विद्यमानेषु सर्वेषु सूत्रगणेषु अत्र सूत्राणि क्रमशः न सन्ति, अत्र मिश्रितानि एव सन्ति। तर्हि वयं क्रमं कथं जानीमः अथवा एतेन आधारेण वयं यदि पठामः तर्हि अवश्यं क्रमं वयं ज्ञातुं न शक्नुमः। अतः मया अपरापि एका आवलिः मया निर्मिता वर्तते। अत्र इमाम् आवलिं पश्यामः चेत् अत्र अस्मिन् प्रकरणे हल् सन्धिप्रकरणे यानि सूत्राणि अस्माभिः पठिष्यन्ते तानि सर्वाणि सूत्राणि अपि अत्र अष्टाध्यायीक्रमेण तत्र स्थापितानि सन्ति, तथा तानि सूत्राणि गणशः स्थापितानि अपि सन्ति। इत्युक्ते अत्र कानि हल् सन्धिकार्याणि भवन्ति, तानि कार्याणि केन क्रमेण भवन्ति इत्यपि अनेन ज्ञातुं शक्नुमः। अत्र उदाहरणं पश्यामः चेत् तत्र परन्तु एकं स्मर्तव्यम्, अत्र सर्वाणि सूत्राणि न सन्ति। अत्र हल् सन्धिप्रकरणे यानि सूत्राणि अपेक्षितानि तानि एव सूत्राणि अत्र सन्ति। अतः केचन चिन्तयेयुः अहं सम्पूर्णम् अष्टाध्यायीं कण्ठस्थीं करोमि, इत्युक्ते त्रिपादीं कण्ठस्थीं करोमि इति केचन भवेयुः। परन्तु मम सूचना का अस्ति इति चेत् अस्मिन् स्तरे, अत्र अस्मिन् प्राथमिकस्तरे सर्वाणि सूत्राणि कण्ठस्थीं मा कुर्वन्तु। तदपेक्षया केवलम् इमानि एव हल् सन्धिसूत्राणि एकवारं कण्ठस्थीकर्तुं शक्नुवन्ति चेत् कुर्वन्तु, नो चेत् क्रमशः एकवारं जानन्तु पर्याप्तम्। यदा वयं विसर्गसन्धिं वयं पठितुम् आरभामहे तत्रापि इमामेव आवलिं वयं स्वीकुर्मः, मध्ये मध्ये विसर्गसन्धिसूत्राणि अत्र योजयित्वा तैः साकं वयं पठामः। अवगम्यते इति मन्ये। प्रथमम् इदानीं हल् सन्धिसूत्राणि क्रमशः वयं स्वीकृतवन्तः, तानि वयं तस्मिन्नेव क्रमे वयं पठामः। तस्मिन् क्रमे पठामः इत्यस्य अपेक्षया तस्मिन्
सः तं क्रमं वयं ज्ञास्यामः। यदा वयं विसर्गसन्धिं वयं पठामः तदानीम् अस्यामेव आवल्यां विसर्गसन्धिसूत्राणि प्रायशः 10 सूत्राणि वा 15 सूत्राणि वा भवन्ति। तानि सूत्राणि पुनः मध्ये मध्ये योजयित्वा सम्पूर्णम् आवलिं पुनः पठामः। तद्वदेव यदि वयम् अग्रे चरामः तत्र पुनः यदि त्रिपाद्याः सूत्राणि भवन्ति पुनः अस्यामेव आवल्यां मध्ये मध्ये योजयित्वा गच्छामः चेत् तदानीम् अस्माभिः सम्यक् ज्ञायते विसर्गसन्धिसूत्राणि कुत्र भवन्ति, कयोः प्रकरणयोः मध्ये विसर्गसन्धिः भवति, कयोः प्रकरणयोः मध्ये छुत्वसन्धिः भवति, तत्सर्वं वयं ज्ञातुं शक्नुमः। अतः इयमावलिः आरम्भे वयं स्थापयामः। अतः यावत्पर्यन्तम् अयं क्रमः अस्माकं बुद्धौ तिष्ठति तावत्पर्यन्तम् इमाम् आवलिम् एकवारं लिखित्वा स्थापयन्तु अथवा एकवारं मुद्रणं स्वीकृत्य स्थापयन्तु। ताम् आवलिं पुनः पुनः वयं पश्यामः। अतः क्रमः अस्माभिः ज्ञायते। अस्तु, इदानीं स्थूलतया एकवारम् अत्र इमाम् आवलिम् एकवारं पश्यामः। अत्र आरम्भे जष्टुवं पदान्तजष्टुवं तत्र भवति जलां जशोन्ते इत्यनेन। पुनः तत्र ऋत्वप्रकरणम् इति किञ्चन प्रकरणं तत्र भवति। तत्र प्रायशः 15 सूत्राणि भवन्ति। इट्स् क्लोस् टु 15 सूत्रम्स्, परन्तु सर्वाणि सूत्राणि वयं न पठामः। अत्र कति सन्ति, 8 वा 7 सूत्राणि सन्ति। इमानि 7 सूत्राणि वयं पठामः। अत्र अनुनासिकः पूर्वस्य तु वा इत्यस्मात् आरभ्य कानां रेटिते एतावत्पर्यन्तम्। ततः परम् एकं विसर्गसन्धिसूत्रं तत्र भवति, खरवसानयो विसर्जनीयः इति एकं सूत्रं। पुनः ततः परम् अनुस्वारप्रकरणं भवति। तत्र अनुस्वारसम्बद्धकार्याणि तत्र भवन्ति। तत्र मोनुस्वारः नश्च पदान्तस्य झलि, मोराजिसमक्वौ हेमपरे व नपरे नः, ङ्नोः कुक्टुक्षरि, ङहसि धुट् नश्च शितुक्, ङमो ह्रस्वात् ङमन्नित्यम्। ततः परं पुनः विसर्गसूत्रद्वयं तत्र भवति। विसर्जनीयस्य सः कुपोः खपौ च। पुनः ततः परं शुत्वसूत्राणि तथा ष्टुत्वसूत्राणि अपि भवन्ति। अत्र पुनः 5 सूत्राणि भवन्ति। स्तोः श्चुनाश्चुः, ष्टुनाष्टुः, नापदान्ताठोरणा, तोहोषि शात्। ततः परम् अनुनासिकविधायकं सूत्रमेकं भवति। यरानुनासिके अनुनासिको वा। ततः परं द्वित्वविधायकानि सूत्राणि 7 भवन्ति। तत्र अचोरः, अभ्यां द्वे, अनचि च, शरोचि एतानि सूत्राणि गतकक्षायां वयं दृष्टवन्तः। तानि सूत्राणि अत्र भवन्ति। अतः द्वित्वकार्याणि अनुनासिककार्यात् परं करणीयानि, तथा जष्ट्वकार्यात् पूर्वं करणीयानि, परन्तु तत्र विशेषः कश्चन वर्तते, वयम् अग्रे पश्यामः। पुनः ततः परं जष्ट्वसूत्रमेकं भवति। जलां जश् जषि इति एकं सूत्रं। पुनः ततः परं चत्वार्थं सूत्रद्वयं भवति। खरि च वावसाने। ततः परं परसवर्णविधायकानि सूत्राणि 3 भवन्ति। अनुस्वारस्य ययि परसवर्णः, वापदान्तस्य तोर्लि। पुनः पूर्वसवर्णस्य सूत्रद्वयं भवति। उदस्थास्तम्भोः पूर्वस्य झयो होन्यतरस्यां। पुनः चतुर्विधायके एकं सूत्रं षष्ठोटि। पुनः लोपकार्यार्थम् एकं सूत्रं झरोझरि सवर्णे। आहत्य प्रायशः अत्र 40 सूत्राणि भवन्ति इति मन्ये। अत्र परिभाषासूत्राणि न सन्ति, संज्ञासूत्राणि अपि न सन्ति। तथा तत्र सूत्रद्वयं तुगागमविधानार्थं सूत्रद्वयं भवति। छे च तथा पदान्ताद्वा। अत्र इमे 2 सूत्रे अपि तत्र 6ठ अध्यायस्य प्रथमपादे सन्ति। प्रथमपादे स्तः तत्र पदान्ताद्वा इत्यस्मात् परमेव तत्र इकोनिचि सूत्राणि भवन्ति। अत्र अस्माकम् अच्सन्धि सूत्राणि तुगागमात् परमेव भवन्ति, परन्तु इमे 2 सूत्रे अपि त्रिपाद्याः बहिः वर्तेते इति कारणेन अत्र अस्याम् आवल्यां मया न स्वीकृते।
अतः अत्र यदि वयं हल् सन्धिं वयं पठामः तदानीं तत्र कानि अन्तःप्रकरणानि सन्ति यथा जष्टुं ऋत्वं विसर्गादेशः अनुस्वारः श्चुत्वं ष्टुत्वम् इत्येवम् अत्र कानि अन्तःप्रकरणानि सन्ति इति ज्ञातव्यं प्रथमं। द्वितीयं तानि प्रकरणानि केन क्रमेण भवन्ति इत्यपि ज्ञातव्यं। तृतीयं तेषु प्रकरणेषु प्रत्येकं प्रकरणे कति सूत्राणि भवन्ति, तेषु सूत्रेषु किं सूत्रम् अथवा कानि सूत्राणि मुख्यानि औत्सर्गिकसूत्राणि भवन्ति तथा कानि सूत्राणि उपसूत्राणि भवन्ति। उदाहरणम् अत्र ष्टुत्वं ष्टुत्वम् इति स्वीकुर्मः चेत् तत्र स्तोः ष्टुनाष्टुः ष्टुनाष्टुः इमे द्वे अपि मुख्ये सूत्रे भवतः, परन्तु अन्ये सूत्राणि उपसूत्राणि भवन्ति। उपसूत्राणि नाम तत्र नियमसूत्राणि भवितुमर्हन्ति, परिभाषासूत्राणि, नियमसूत्राणि, संज्ञासूत्राणि, अपवादसूत्राणि सर्वाणि अपि उपसूत्राणि एव भवन्ति। अतः नापदान्ताट्टोरणां तोषि तथा शात् एतानि सूत्राणि उपसूत्राणि भवन्ति। पुनः अतः कस्मिन् क्रमे प्रकरणानि भवन्ति, तेषु प्रकरणेषु कति सूत्राणि सन्ति, पुनः तेषु सूत्रेषु कानि औत्सर्गिकसूत्राणि कानि उपसूत्राणि, पुनः तेषां सूत्राणां क्रमः कः, एतत् सर्वम् अस्माभिः स्पष्टं ज्ञातव्यम्। अत्र एकं पुनः स्मर्तव्यम्, अत्र यद्यपि पूर्वतरा सिद्धम् इत्येतत् असिद्धप्रकरणं प्रवर्तते, तत्र पुनः अपवादाः बहवः भवन्ति मध्ये मध्ये, वयं यथास्थानं वयं तत् ज्ञास्यामः। इदानीम् अस्माकं पाठे इदानीम् अस्माकं वर्गे कस्मिन् क्रमे वयं पठामः, अष्टाध्याय्याः क्रमे पठामः वा अथवा लघुसिद्धान्तकौमुद्याः क्रमे पठामः वा इति पृच्छामः चेत् प्रायशः उभयमपि नास्ति इत्येव अहं वदामि। यतः अत्र मम क्रमः कथं भवति इति पृच्छामः चेत् अत्र प्रकरणशः भवति, प्रायशः तद् लघुसिद्धान्तकौमुद्याः प्रकरणक्रमः अस्माभिः स्वीक्रियते। पुनः प्रकरणे सूत्राणि अष्टाध्यायीक्रमेण वयं पठामः, अवगम्यते इति मन्ये। इदानीं लघुसिद्धान्तकौमुद्याम् आरम्भे ष्टुत्वं ष्टुत्वम् अस्ति, ततः परम् अनुनासिकसन्धिः भवति, एवं क्रमः अस्ति। तत् क्रमं स्वीकुर्मः। तस्मिन् क्रमे सूत्राणि वयम् अष्टाध्यायीक्रमेण वयं पठामः। किमर्थम् इति पृच्छामः चेत् यदि अष्टाध्यायीक्रमेण वयं पठामः तदानीम् अनुवृत्तिज्ञानं सम्यक् भवति। इदानीं कस्मात् सूत्रात् परं किं सूत्रं भवति एतत् सम्यक् ज्ञातुं शक्नुमः। इदानीं तोः षि शात् इत्येतत् सर्वम् अस्ति, तत्र नकारस्य न इत्यस्य अनुवृत्तिः तत्र भवति इति ज्ञातुं शक्नुमः। यदि क्रमः परिवर्तते तर्हि अनुवृत्तिज्ञानं न भविष्यति। अतः मया क्रमः कः क्रमः आश्रयते अत्र इति चेत् प्रकरणक्रमः लघुसिद्धान्तकौमुदीतः भवति, परन्तु सूत्रक्रमः अष्टाध्यायीतः भवति, अतः मिश्रणं भवति। प्रायशः अहं प्रथमवारम् अहं यथा पठितवान् इति अहं प्रथमं लघुसिद्धान्तकौमुदीक्रमं पठितवान्, तत्र भ्रमः अभवत्। पुनः अष्टाध्यायीक्रमं पठितवान्, तत्रापि भ्रमः अभवत्। अहम् एतत् द्वयं यत्र अहं मेलयित्वा अहं पठितवान् तदानीं मम स्पष्टता अभवत्। अतः तमेव क्रमम् अहम् अत्र पाठयामि। यदि तत्र प्रश्नाः अथवा सन्देहः भवति अथवा आक्षेपाः भवन्ति कृपया सूचयन्तु। अस्तु, इदानीम् अत्र कस्मिन् क्रमे कथं पठामः इति चेत् लघुसिद्धान्तकौमुदी आरम्भे ष्टुत्वं भवति, परन्तु वयं पूर्वमेव वयं जष्टुम् आरब्धवन्तः प्रथमं। द्वितीयम् अत्र सर्वत्र अपि जष्ट्वकार्यं प्रथमं भवति, अत्र पदान्तजष्ट्वं प्रथमं भवति। अतः जष्ट्वं वयं समापयामः, ततः परं लघुसिद्धान्तकौमुदीक्रमे गच्छामः। अतः प्रथमम् अस्माकं क्रमः कथं भवति चेत् प्रथमं जष्ट्वप्रकरणं वयं पठामः, तत्र सूत्रद्वयं, तत्र एकं सूत्रं समापितम्। अत्र द्वित्वसूत्राणि तथा जष्ट्वे एकं सूत्रं वयं समापितवन्तः। अतः अवशिष्टम् एकं सूत्रं समाप्य ततः परं लघुसिद्धान्तकौमुदीक्रमे गच्छामः। तत्र ष्टुत्वं ष्टुत्वं तत् प्रथमं भवति, ततः परम् अनुनासिकसन्धिः, ततः परं चर्त्वं, ततः परं परसवर्णेषु
तोर्लि इति एकं सूत्रं पठामः। अत्र अन्ये द्वे सूत्रे अनुस्वारसम्बन्धसूत्राणि इति कारणेन अनुस्वारप्रकरणे सह वयं पठिष्यामः। ततः परं पूर्वसवर्णः अत्र तोर्लि, ततः परं पूर्वसवर्णः एतत् प्रकरणं वयं पठामः। ततः परं चत्वं, ततः परं लोपः, ततः परं वयम् अनुस्वारप्रकरणं वयं स्वीकुर्मः। तत्र इमे द्वे सूत्रे अपि योजयित्वा वयम् अनुस्वारप्रकरणं वयं पठिष्यामः। ततः परं ऋत्वप्रकरणं भविष्यति, ततः परं विसर्गसन्धिप्रकरणं भवति। अयमेव क्रमः अत्र अस्मिन् वर्गे आश्रयते। अस्तु, धन्यवादः। वयम् अग्रिमकक्षायां मिलिष्यामः।